धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवा मामका पाण्डवात्सैव किमकुर्वत सञ्जय अशोच्वानन्वशोचस्व प्रज्ञावादां च भाषसे गतासु न गतासूं च नानुशोचन्ति पंडित न त्वेवाहं जातु नासं न त्वं नेमे जनाधिप न चैनावः भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहि कौमारं यौवनं जरा तथा देहान्तरप्राप्ति धीरस्तत्त्वनमुह्यते कार्पण्यदोषोपहतस्वभावः पृच्छामि त्वधर्मसम्मूढचेता यश्चेयस्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमां त्वां प्रपन्नं वासांसि जीर्णान्ति यदा विहाय नावानि गृह्णाति नरोपराणि तथा शरीराय विहारजिज्ञास्य अन्यायि सम्यायि नवानि देहि मातान् स्पर्शात्तु कौन्तेय शीतोष्णसुखदुःखदा